इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्यवार्ताः। भारत इस्राइल देशौ आतंकवादं विरुध्य शून्यसहिष्णुतां प्रकटितवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी अद्य इस्राइल देशस्य प्रधानमन्त्रिणा बेन्यामिन नेतन्याहू वर्येण सह दूरभाषे संवादम् अकरोत्। विदेशमन्त्रिणा डॉ एस जयशंकरेण आतंकवादिभ्यः प्रशिक्षण प्रदानाय दशकेभ्यः शिविरसञ्चालनाय च पाकिस्तानस्य आलोचना कृता। छत्तीसगढ़स्य सुकमा जनपदे अद्य 26 नक्सलवादिभिः आत्मसमर्पणं कृतम्। दिल्ली आरक्षिबलेन गतरात्रौ दिल्ल्यां रामलीला मैदानक्षेत्रं निकषा अवैधनिर्माणं विरुध्य प्राथमिकी पञ्जीकृत्य 5 जनाः निगृहीताः। घटनायां 5 आरक्षिणः अपि व्रणिताः। आईसीसी इति अन्ताराष्ट्रिय क्रिकेट परिषदा ऐषमः 20-20 विश्वचषकस्पर्धायाः अन्यत्र आयोजनसम्बद्धा बांग्लादेशस्य प्रार्थना निराकृता। अपि च बैडमिण्टन स्पर्धायां पीवी सिन्धुः मलेशिया ओपन क्रीडायाः प्रागुपान्त्यचक्रे प्रविष्टा। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य इस्राइल देशस्य प्रधानमन्त्रिणा बेन्यामिन नेतन्याहू वर्येण सह दूरभाषे संवादम् अकरोत्। तेन भारत इस्राइल देशयोः रणनीतिक सहभागितायाः दृढीकरणाय चर्चा कृता। उभाभ्यां नेतृभ्यां लोकतान्त्रिक मूल्यानां परस्पर विश्वासस्य दूरदर्शी दृष्टिकोणस्य च आधारे भारत इस्राइल रणनीतिक सहभागितानां दृढयितुं प्राथमिकताः अभिज्ञाताः। उभाभ्याम् आतंकवादस्य सर्वाणि रूपाणि अभिव्यक्तयश्च कथमपि न सोढुं स्वीयं दृष्टिकोणं पुनः प्रकटितम्। आतंकवादं निराकर्तुं च प्रतिबद्धतायाः पुष्टिः कृता। उभाभ्यां नेतृभ्यां परस्परं नववर्षस्य शुभकामनाः प्रदत्ताः। देशद्वयस्य नागरिकेभ्यः शान्तेः समृद्धेश्च कामना कृता। विदेशमन्त्रिणा डॉ एस जयशंकरेण आतंकवादिभ्यः प्रशिक्षण प्रदानाय दशकेभ्यः शिविरसञ्चालनाय च पाकिस्तानस्य आलोचना कृता। विदेशमन्त्री अवोचत् यत् वैश्विक परिदृश्ये कूटनीतिक स्थितौ भारतस्य सम्बन्धाः पाकिस्तानेन सह तस्य आतंकवादाय समर्थनकारणेन यथावत् प्रवर्तिष्यन्ते। अमुना एतत् वक्तव्यम् अद्य लग्जमबर्ग नगरे भारतीय समुदायेन सह संवादे प्रदत्तम्। तेनोक्तं यत् जगति कोऽपि देशः प्रतिवेशिभिः सह तादृशः व्यवहारः न करोति यादृशो व्यवहारः पाकिस्तानेन क्रियते। Show me in the world in this day and age any country which actually has pursued the kind of policies which Pakistan has against its neighbor. That for decades you've had these training camps, not secret training camps at all, training camps in the big cities of Pakistan, very open, where the state, the military supports terrorism, and they've tried to normalize it as though it's their right to do it. I mean, nobody buys it anymore. I mean, everybody knows that these are people who are supported the state. डॉ एस जयशंकरः सबलं प्रत्यपादयत् यत् भारतं प्रतिवेशिभिः सह तेषां नीतीनाम् अनुगुणं व्यवहारं करिष्यति। पाकिस्तानं विरुध्य सिन्दूराभियानविषये विदेशमन्त्रिणा यूरोपीय देशानां प्रतिक्रियाः अपि उल्लेखिताः। In this day and age, countries, they will do things only if it is of direct benefit. They will offer you free advice. If something happens, they'll say, no, please don't do that. It worries us if there is tension. Sometimes you hear people saying, like it happened during Operation Sindhu. Now, if you ask them, saying, oh, really, you're worried? Why don't you look at your own region and ask yourself, what are the levels of violence there? How much risks have you taken? How much worry the rest of us have about what you are doing? But that's the nature of the world. People, what they say is not what they do, and we have to accept it in that spirit as well. वेनेजुएला देशे अमेरिकीय सैन्य कार्याचरण विषये विदेशमन्त्रिणा चिन्ता प्रकटिता। अमुना तत्रत्य जनानां सुरक्षा कल्याणं च अध्यर्थिते। We are concerned at the developments, but we would really urge all the parties involved to now sit down and come to a position which is in the interest of the well-being, the safety of the people of Venezuela, because at the end of the day, that is our concern.
विदेशमन्त्री अवोचत् यत् अस्मिन् वर्षे यूरोपीय देशैः सह भारतस्य सम्बन्धेषु परिष्कारो भविष्यति। विदेशमन्त्रिणा यूरोपीय देशैः सह सम्बन्ध सुदृढीकरणाय भारतीय प्रवासिनां भूमिका श्लाघिता। तेन भारत लग्जमबर्गयोः राजनीतिक व्यापारिक प्रौद्योगिक क्षेत्रेषु महत्वपूर्ण सम्बन्धाः अपि प्रकाशिताः। छत्तीसगढ़स्य सुकमा जनपदे अद्य 26 नक्सलवादिभिः आत्मसमर्पणं कृतम्। एतेषु 13 नक्सलवादिषु 37 लक्षरूप्यकाणां पुरस्कारः आसीत्। आरक्षि अधीक्षकस्य किरण चौहानस्य अनुसारं 7 महिलाः समेत्य एतैः नक्सलवादिभिः पूना मार्गे पुनर्वासाभियानस्य अन्तर्गतं वरिष्ठारक्षिणः CRPF इति बलस्य अधिकारिणां च समक्षम् आत्मसमर्पणं कृतम्। तेनोक्तं यत् एते माओवादिनः पीपल्स लिबरेशन गुरिल्ला आर्मी बटालियन इत्यस्य दक्षिण बस्तर संभागस्य आन्ध्र ओडिशा सीमायां च सक्रियाः आसन्। सममेव इमे छत्तीसगढ़स्य अबुझमाड़ सुकमा जनपदयोः ओडिशायाश्च सीमावर्ति क्षेत्रेषु हिंसायाः घटनासु सम्मिलिताः आसन्। आत्मसमर्पणकर्तृभ्यः प्रत्येकं नक्सलवादिभ्यः 50,000 रूप्यकाणां साहाय्यं प्रदीयते। प्रशासनस्य नीतेः अनुसारं तेषां पुनर्वासोऽपि विधास्यते। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। दिल्ली आरक्षिबलेन गतरात्रौ दिल्ल्यां रामलीला मैदान क्षेत्रं निकषा अवैध निर्माणं विरुध्य विहिते प्रयासे प्रस्तरक्षेपघटनायां 5 जनाः निगृहीताः। आरक्षिबलेन प्रकरणेऽस्मिन् प्राथमिकी अपि पञ्जीकृता। वार्ताहरैः सह वार्तालापं कुर्वन् आरक्षिबलस्य उपनिदेशकः अवदत् यत् उच्चन्यायालयस्य निर्देशानुसारं देहली नगरनिगमः ध्वंसम् अकरोत्। सः अवदत् यत् अस्यां घटनायां 5 आरक्षिणः अपि व्रणिताः। जो भी डेमोलिशन जो कैरी कर रहे हैं वो एमसीडी कर रहे हैं, तो एमसीडी इज द मेन नोडल एजेंसी। हम तो सिक्योरिटी एजेंसी है। एमसीडी अगर हमें रिक्वेस्ट करेंगे डिपेंडिंग अपॉन एक्सिस्टिंग सिचुएशन वी विल सपोर्ट। हमें आरएफ की कंपनी भी मिला था, सीआरपीएफ की कंपनी भी मिला था। हमने जितना भी फोर्स मिला उनको इस डेमोलिशन साइट के अलावा एरिया में भी डिप्लॉय किया। प्रधानमन्त्री नरेन्द्र मोदी रविवासरे गुजराते सोमनाथ स्वाभिमान पर्वणि सहभागं करिष्यति। अस्य पर्वणः अन्तर्गतं सोमनाथे आवर्षं कार्यक्रमाः आयोजयिष्यन्ते। सोमनाथे सञ्जातस्य प्रथमाक्रमणस्य अस्मिन् वर्षे 100 वर्षाणि पूर्णानि भवन्ति। अस्य मासस्य 21 दिनाङ्के नवदिल्ल्याः भारतमण्डपे 3 दिवसीयं भारत अन्ताराष्ट्रिय लोकतन्त्र निर्वाचन प्रबन्धन सम्मेलनम् आयोजयिष्यते। एतत् सम्मेलनं भारत निर्वाचन आयोगस्य तत्त्वावधाने भारतीय अन्ताराष्ट्रिय लोकतन्त्र निर्वाचन प्रबन्धन संस्था, अन्ताराष्ट्रिय लोकतन्त्र निर्वाचन सहायता संस्थया च सहयुक्तरूपेण आयोज्यते। महानिदेशकः राकेश वर्मा अवदत् यत् सम्मेलनस्य विषयः सर्वसमावेशी शान्तिपूर्ण स्थितिस्थापक सुस्थिर विश्वस्य कृते लोकतन्त्रम् इति वर्तते, यस्मिन् निर्वाचनप्रक्रियाः निर्वाचनप्रबन्धसम्बद्धाः च विषये चर्चा भविष्यति। इसरो इति भारतीयान्तरिक्षानुसन्धानसङ्घटनम् अस्य मासस्य 12 दिनाङ्के PSLV-C62 इति अभियानस्य प्रक्षेपणं करिष्यति। सामाजिक अन्तर्जाल सन्देशेन इसरो संसूचितवान् यत् आन्ध्रप्रदेशस्य श्रीहरिकोटा स्थितात् सतीश धवन अन्तरिक्ष केन्द्रात् प्रातः 7:10 उपग्रहस्य प्रक्षेपणं भविष्यति। अस्य अभियानस्य मुख्यभारः भूनिरीक्षण उपग्रहः EOSN-1 इति अस्ति, यः रक्षानुसन्धान विकास संघटनेन रणनीतिक प्रयोजनार्थं विकसितः अभासित उपग्रहः अस्ति। एतत् अभियानं विविध भारतीयान्तराष्ट्रिय उपभोक्तृभ्यः 18 सहयात्री उपग्रहान् अपि वहति। ICC इति अन्ताराष्ट्रिय क्रिकेट परिषदा ऐषमः 20-20 विश्वचषक स्पर्धायाः अन्यत्र आयोजनसम्बद्धा बांग्लादेशस्य प्रार्थना निराकृता। BCCI इत्यनेन बांग्लादेश दलस्य पूर्णसुरक्षायाः आश्वासनं प्रदत्तम्। अन्ताराष्ट्रिय क्रिकेट परिषदा प्रोक्तं यत् विश्वचषक स्पर्धायाः स्थानान्तरणस्य किमपि स्पष्टं कारणं नास्ति इति
वार्ताः।